हरिः ओम् श्रीगुरुभ्यो नमः। हरिः ओम् शुक्लाम्बरधरं विष्णु शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। पीताम्बरं करविराजितशङ्खचक्रं कौमोदकी सरसिजं करुणासमुद्रं राधासहायमति सुन्दरमन्दहासं वातालये श्रमनिशं हृदि भावयामि। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् अष्टमं दशकम् प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं च एवं तावत् प्राकृत प्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्मा ब्रह्मा भूयस्त्वत्त एवाप्य वेदान् सृष्टिं चक्रे पूर्वकल्पोपमानाम् सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताश्चरजनी बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशां पुनरहर्मुख कृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग्ब्राह्मकल्पजनुषाञ्च परायुषान्तो सुप्तप्रबोधनसमास्ति तथापि सृष्टिः पञ्चाशदब्दमधुना स्ववयोर्धरूपम् एकं परार्धमधिवृत्य हि वर्तते सौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासान् दिनावसानेत सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलिल्ये जगन्ति च त्वज्जठरं समीयुः तदेदमे कार्णवमास विश्वम् तवैव वेशे पणिराजिशेषे जलैकशेषे भुवने स्म शेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशता किलादौ त्वया प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्राखिल जीवदाम्ना चतुर्युगाणां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमः प्रबुद्धा प्राबोधयत्वां किल विश्वनाथ विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकान् अखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु ददाथ दृष्टिम्
ततस्त्वदीया दयिनाभिरन्ध्रात् उदञ्चितं किञ्चन दिव्यपद्मम् निलीननिःशेषपदार्थमाला संक्षेपरूपं मुकुलायमानम् तदेतदम्बोरुहकुड्मलन्ते कलेबरात्तोयपथे प्ररूढम् बहिर्निरीतं परितस्फुरद्भिः स्वधामभिर्ध्वान्तमलन्यकृन्तत् संकुल्लपत्रे नितरा विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्मा विधिराविरासीत् स्वयं प्रबुद्धा किल वेदराशिः अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्तमुत्तापितपद्मयोनिः अनन्तभूमामरोगराशिं निरुन्धिवातालय वासविष्णो इति श्रीमन्नारायणीये प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णन चेति अष्टमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ नवमं दशकं जगत्सृष्टिवर्णनम् स्थितः स कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्विदितमम्बुदा उदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रतिदिशौ विवृत्ताननः चतुर्वतनतामगाद्विगसदष्टदृष्ट्यम्बुजाम् महार्णवविगूर्णितं कमलमेव तत् केवलम् विलोक्य तदुपाश्रयन् तव तनुं तु नालोकयन् कयेष कमलोदरे महति निस्सहायो ह्यहम् कुतस्विदितमम्बुजं समजनीति चिन्तामगात् अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्राद्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेबरं दृष्टवान् ततः सकलनालिका विवरमार्गगो मार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषण्ण एकाग्रदीः समाधिबलमादधे भवदनुग्रहैकाग्रही शतेन परिवत्सरैर्दृढसमाधिबन्धोल्लसत् प्रबोधविशदीकृतः स खलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा व्यचष्टपरितुष्टदीर्भुजगभोगभागाश्रयम् किरीटमकुटोल्लसत्कटकहारकेयूरयुं मणिस्फुरितमेकलं सुपरिवीतपीताम्बरम् कलाय कुसुमप्रभं गलतलोल्लसत्कौस्तुभम् वपुस्तदयि भावये कमलजन्मने दर्शितम् श्रुतिप्रकरदर्शित प्रचुरवैभव श्रीपते हरे जय जय प्रभो पदमुपैषि दृष्ट्यादृशोः कुरुष्वदियमाशु मे भुवने निर्मितौ कर्मटा इति द्रुहिणवर्णितः स्वगुणबंहिमा पाहि माम् लभस्व भुवनत्रयी रचन दक्षतामक्षताम् गृहाणमदनुग्रहं कुरु तपश्च भूयो विधे भवत्वकिल साधनी मयि च
भक्तिरत्युत्कटे युधीर्य गिरमाददा मुदितचेतसौ वेधसम् शतं कृततपास्ततः स खलु दिव्यसंवत्सरान् अवाप्य च तपोबलं मतिबलं च पूर्वाधिकम् उदीक्ष्य किल कम्पितं पयसि पङ्कजं वायुना भवद्बलविजृम्भितः पवनपातसी पीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रववृते प्रजानिर्मितौ तथाविध कृपाभरो गुरुमरुत्पुराधीश्वर त्वमाशु परिपाहि मां गुरुदयोक्षितैरीक्षितैः इति श्रीमन्नारायणीये जगत्सृष्टिवर्णनं नाम नवमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ दशमं दशकं सृष्टिवैविध्यवर्णनम् वैकुण्ठवर्धितबलोत भवत्प्रसादात् अम्भोजयोनिरसृजत् किल जीवदेहान् स्तास्नूनि भूरुहमयानि तथा तिरश्चाम् जातिं मनुष्यनिवहानपि देवभेदान् मिथ्याग्रहास्मि मतिराग विकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां ससृष्ट्वा उद्दामतामस पदार्थ विधान दूनः तेने त्वदीय चरण स्मरणौ विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्दम् भूयः सनातन मुनिञ्च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्य मानाः त्वत्पादभक्तिरसिका जगृहुर्नवाणी तावत् प्रकोपमुदितं प्रतिरुन्दतोऽस्य भ्रूमत्यदो जनिमृदो भवदेकदेशः नामानि मे कुरु पदानि च हा विरिञ्चे त्यादौ रुरोद किल तेन स रुद्रनामा एकादशाह्वयतया च विभिन्नरूपम् रुद्रो विधाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राहः प्रजा विरचनाय च सादरन्तम् रुद्राभिसृष्टभयदाकृति रुद्रसङ्ग सम्पूर्यमाण भुवनत्रय भीतचेताः मामा प्रजासृज तपश्चर मङ्गलायेत्याचष्टतं कमलभूर्भवदीरितात्मा तस्यात् सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिराः क्रतुमुनिः पुलः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकानभिसृजन्नथ कर्दमञ्च वाणी विधाय विधिरङ्गज सङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन् निजाननगणा चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमत देहमजो विभज्य स्त्रीपुंसभावमभजन्मनु तत्त्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयंस्त्वम्
गोविन्द मारुतपुरेश निरुन्दिरोगान्। इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनं नाम दशमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अत एकादशं दशकं सनकादीना वैकुण्ठप्रवेशवर्णनं जयविजयशापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं च क्रमेण सर्गे परिवर्धमाने कदापि दिव्या सनकादयस्ते भवद्विलोकाय विकुण्ठलोकम् प्रपेदिरे मारुतमन्दिरेश मनोज्ञनैः श्रेयसकाननाद्यैः अनेकवापी मणिमन्दिरैश्च अनोपमन्तं भवतो निकेतं मुनीश्वराः प्रापुरतीतकक्ष्याः भवद्दिदृक्षून् भवनौ विविक्षून् द्वास्तौ जयस्तान् विजयोऽप्यरुन्धाम् तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवान् दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिर्नोस्त्विति नेमतुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरां सार्पितचारुबाहुः आनन्दयंस्तानभिराममूर्त्या प्रसाद्य गीर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथावत पार्षदौ तौ सम्भ्रमयोगेन भवैस्त्रिभिर्माम् उपेतमित्यात्तकृपण्यगादीः त्वदीयभृत्यावत काश्यपात्तौ सुरारिवीरा उदितौ दिदौ द्वौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकम् रुषान्यरुन्दान् निजवासनान्धौ तयोर्हिरण्याक्ष महासुरेन्द्रः रणाय धावन्ननवाप्तवैरी भवत्प्रियाङ्क्ष्मां सलिले निमज्य चचार गर्वाद् विनदन् गदावान् ततो जलेशात् सदृशं भवन्तं निशम्य बभ्राम गवेषयं स्वाम् भक्तैकदृश्य स कृपानिधे त्वं निरुन्धिरोगान् मरुदालयेश इति श्रीमन्नारायणीये सनकादीना वैकुण्ठप्रवेशं जयविजयशापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं चेति एकादशं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ द्वादशं दशकं वराहावतारवर्णनं भूम्युद्धरणवर्णनं च स्वायम्भुवो मनुरतो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नां स्रष्टारमापशरणं भवदङ्घ्रि सेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यव निर्निमग्ना स्थानं सरोजभव कल्पय तत्प्रजानाम् इत्येवमे
इमेष कथितो मनुना स्वयंभूः अम्बोरुहाक्ष तव पादयुगौ व्यचिन्तीत् हा हा विभो जलमहत् न्यपिबं पुरस्तात् अद्यापि मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणैयतोऽस्य नासापुटात् समभवः शिशुकोलरूपी अङ्कुष्टमात्रवपुरुत्पतितः पुरस्तात् भूयोत कुम्भिसदृशः समजृम्भतास्त्वम् अभ्रे तदाविदमुदीक्ष्य भवन्तमुच्चैः विस्मेरता विधिरगात् सहसूनिभिः स्वैः कोसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेदजितस्य माया इत्थौ विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगर्जित घोरघोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्ताः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तम् तत्स्तोत्रहर्षुलमनाः परिणद्य भूयः तोयाशयौ विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवालधिरवाङ् मुखघोरघोणः तूर्णप्रदीनजलदः परिगूर्णदक्ष्णा स्तोतॄन् मुनीन् शिश्रयन्नवतेरितत्वम् अन्तर्जलन् तदनु सङ्कुलनक्रचक्रम् भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्तान् आकम्पयन् वसुमती मगवेशयस्त्वम् दृष्ट्वा तदैत्यहतकेन रसातलान्ते संवेशितान् झटिति कूटकिटिर्विभो त्वम् आपादुकान् विगणय्य सुरारिखेटान् दंष्ट्राङ्कुरेण वसुधा मदधाः सलीलम् अभ्युद्धरन्नतधरान् दशनाग्लग्नमुत्ताङ्कुराङ्कित इवादिकपीवरात्मा उद्धूतघोरसलिला जलधेरुदञ्जन् क्रीडावराहवपुरीश्वर पाहि रोगात् इति श्रीमन्नारायणीये वराहावतारवर्णनं भूम्युद्धरणवर्णनं चेति 12 दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ 13 दशकं हिरण्याक्षवदवर्णनम्। हिरण्याक्षं तावत् वरद भवदन्वेषणपरं चरन्तं सावर्ते पयसि निजजङ्का परिमिते भवद्भक्तो गत्वा कपटपटुधी नारदमुनिः शनैरुचे नन्दन् धनुजमभिनिन्दं स्तव बलम् समायावी विष्णुर्हरति भवतीयां वसुमतिं प्रभो कष्टं कष्टं किमितमिति तेनाभिगदितः नदन् क्वासौ क्वासाविति समुनिना दर्शितपतः भवन्तं सम्प्रापद्धरणिधरमुद्यन्त मुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विद्यन्तं दिदिसुतमवज्ञाय भगवन् महीन् दृष्ट्वा दंष्ट्रा शिरसि चकिता स्वेन महसा पयोदावादाय प्रसभमुदयुक्ता मृदविधौ गदापाणौ दैत्ये त्वमपि हि गृहीतोन्नतगतः
नियुद्धेन क्रीडन् घटकटरवोद्घुष्टवियता रणालोकौत्सुक्यान् मिलति सुरसङ्गे धृतममुम् निरुन्ध्याः सन्ध्यातः प्रथममिति दात्रा जगदिशे गदोन्मर्दे तस्मिंस्तव खलु गदाया दितिभुवः गदाघातात् भूमौ झटिति पतिताया अहह भोः मृदुस्मरेस्यस्त्वं धनुजकुलनिर्मूलनचणम् महाचक्रं स्मृत्वा करभुवि दधानोरुचिषे ततः शूलकालप्रतिमऋषि दैत्ये विसृजति त्वयि छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या सकलु विधुदं स्वां समतनोत् गलन्माये माया स्त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कणलवनिपाते विधुते तदो माया चक्रे विततगनरोषान्धमनसं गरिष्ठाभिर्मुष्टिप्रहृतिभिरभिघ्नन्तमसुरं स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधीः महाकायः सोऽयन् तव चरणपादः प्रमथितः गलद्रक्तो वक्त्रादपतदृशिभिः श्लाघितगतिः तदा त्वामुद्दाम प्रमदबरविद्योत् हृदयाः मुनीन्द्राः सान्द्राभिस्तुतिभिरनुवन्नद्वरतनुम् त्वचिच्छन्दो रोमस्वपि कुशगणश्चक्षुषि घृतम् चतुर्होतारोऽङ्घ्रौ शृगपि वदने चोदरैडा ग्रहा जिह्वायान्ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यो वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखैर्मुकरैर्मोदितमनाः महीयस्यामृत्या विमलतरकीर्त्या च विलसन् स्वदिष्ण्यं सम्प्राप्तः सुकरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनं नाम त्रयोदशं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ चतुर्दशं दशकं कपिलोपाख्यानं समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तराय हीनं चरितन्ते कथयन् सुकन्निनाय समये खलु तत्र कर्दवाक्यः द्रुहिणच्चाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यं भगवं स्वामयुतं समाश्रिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलिसरोजपाणिपद्मं हसितोल्लसिताननौ विभो त्वं वपुराविष्कुरुषे स्म कर्दमाय स्तुवते पुलकावृताय तस्मै मनुपुत्रीन् दयितान्न वापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरितनारदोपदुष्टः समगात् कर्दममागतिप्रतीक्षम् मनुनोपहृताञ्च देवहूतिम्
तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चननिर्वृतोऽपि तस्या दृढशुश्रूषणया दतो प्रसादम् स पुनस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देव पतेषु देवहूत्या सदवर्षमतव्यतीत्य सोऽयं नवकन्याः समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ता हितकृत्वज्जननोत्सुको न्यवात्सीत् निजभर्तृगिरा भवन्निषेवा निरतायामत देवदेवहूत्या कपिलस्त्वमजायता जनानां प्रतयिष्यन् परमात्मतत्त्वविद्या वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौगात् इति श्रीमन्नारायणीये कपिलोपाख्यानं नाम चतुर्दशं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ पञ्चदशं दशकं कपिलोपदेशः मदिरिह गुणसक्ता बन्धकृत्येष्वसक्ता त्वमृतकृदुपरुन्दे भक्तियोगस्तु सक्तिं महदनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरिति देवहूत्यै न्यगादीः प्रकृतिमहदहङ्काराश्च मात्राश्च भूतान्यभिहृतपि तदसाक्षी पुरुषः पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्या कपिलतनुरिति त्वं देवहूत्यै न्यगादीः प्रकृतिगतगुणौघैर्नाज्यते पूरुषोऽयम् यदि तु सजति सतस्या तद्गुणास्तं भजेरन् मदनुभजन तत्त्वालोचनैः साप्यपेयात् कपिलतनुरिति त्वं देवहूत्यै न्यगादीः विमलमतिरुपात्तैरासनाद्यैर्मदङ्गम् गरुडसमधिरूढन् दिव्यभूषायुधाङ्कम् रुचितुलिततमालं शीलये तानुवेलं कपिलतनुरिति त्वं देवहूत्यै न्यगादीः मम गुणगणलीला कर्णनैः कीर्तनाद्यैः मयि सुरसरिदोगप्रज्ञचित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्यो विजेत्री कपिलतनुरिति त्वं देवहूत्यै न्यगादीः अहह बहुलहिंसा सञ्चितार्थैः कुटुम्बम् प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशतिः गृहसक्तो यातनामय्य भक्तः कपिलतनुरिति त्वं देवहूत्यै न्यगादीः युवति जठरकिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधः पीठयोल्लङ्घ्य बाल्यम् पुनरपि बत मुह्यत्येव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यै न्यगादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाद्वोपगामी मयि निहितमकामं कर्म तु
पथार्थम् कपिलतनुरिति त्वन् देवहूत्यै न्यगादीः इति सुविदितवेद्या देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्घैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थौ वर्तसे प्रागुदीच्या परम किमु बहुक्त्या त्वत्पदाम्बोज भक्तिं सकल भयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं तद्विधूयामयान्मे गुरुपवनपुरेश त्वय्युपादत्स्व भक्तिम् इति श्रीमन्नारायणीये कपिलोपदेशन्नाम पञ्चदशं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते।